ममाद्य देवो वटमूलवासी कृपा विशेषात् कृतसन्निधानः ओङ्काररूपाम् उपदिश्य विद्याम् आविद्यकद्वान्तमपाकरोतु। कलाभिरिन्दोरिव कल्पिताङ्गम् मुक्ता कलावैरिव बद्धमूर्तिम् आलोकये देशिकमप्रमेयम् अनाद्य विद्यातिमिरप्रभातम्। स्वदक्षजानुस्थितवामपादम् पादोदरालङ्कृतयोगपट्टम् अपस्मृतेराहितपादमङ्गे प्रणौमि देव।